विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये। श्रीवेङ्कटाद्रिनिलयः कमलाकामुकः पुमान् अभङ्गुरविभूतिर्नस्तरङ्गयतु मङ्गलम्। विद्याकैरवकौमुदीं श्रुतिशिरःसीमन्तमुक्तामणिं धारान् पद्मभुवः त्रिलोकजननीं वन्दे गिरां देवतां। यत्पादाब्जनमस्क्रियाः सुकृतिनां सारस्वतप्रक्रिया बीजन्यासभुवो भवन्ति कवितानाट्यैकजीवातवः। सर्वेभ्यः नमांसि। आन्ध्रप्रदेशस्य संस्कृतभारतीपक्षतः समायोजितायाम् अस्यां व्याख्यानमालायां यथामति यथाकालं यथाशक्ति साहित्यशास्त्रम् इति विषयम् अधिकृत्य स्तोकं विवक्षामि। वस्तुतः इयं व्याख्यानमाला एतावत् संस्कृत अनुरागिणः विद्यन्ते, एवं संस्कृतशास्त्राणां विषये बद्धश्रद्धाः विद्योतन्ते, तेषां कृते एव इयं व्याख्यानमाला आयोजिता अस्ति। व्याख्यानमालायां ये उपन्यासाः भवन्ति तान् सर्वान् उपन्यासान् श्रुत्वा ते सर्वेपि संस्कृतशास्त्राणि तत्र पठितुम् आगच्छन्ति इति विश्वासः। अतः मदीयम् एतदपि व्याख्यानं केवलं तत्र ये संस्कृतभाषा अनुरागिणः विद्यन्ते, संस्कृतशास्त्रजिज्ञासवः विद्यन्ते, तेषां कृते एव न तु पण्डितानां। तादृशं पाण्डित्यं मयि न विद्यते। केवलं एतावत् इदमिदानीमेव अस्मिन् विषये तत्र विशेषरूपेण बद्धश्रद्धाः तेषां कृते एव इदं व्याख्यानमस्ति। पूर्वेभ्यः भामहादिभ्यः सादरं विहिताञ्जलिः वक्षे साहित्यशास्त्रस्य वैभवन्तु यथामति। वयं प्रतिदिनं शास्त्रम् इति पदं शृणुमः। तत्र शास्त्रशब्देन सर्वेषां मनसि न्यायशास्त्रं, व्याकरणशास्त्रं, मीमांसाशास्त्रम् इत्यादि शास्त्राण्येव तेषां मनसि आगच्छन्ति। किन्तु वस्तुतः शास्त्रमिति शब्दः वेदे एव तत्र विशेषरूपेण रूढः अस्ति। अस्तु नाम साहित्यशास्त्रम् इति अद्यतनशीर्षिका भवति। साहित्यशास्त्रम् इति यः शब्दः श्रूयते तत्र तस्मिन् साहित्यम् इति शब्दश्रवणेन अस्माकं मनसि बह्व्यः भावनाः प्रादुर्भवन्ति। साहित्यं नाम किं? शास्त्रं वा उत वाङ्मयं वा? तत्र किं तत् परिमितं वा अपरिमितं वा? अयं शब्दः कुत्र रूढः? वाङ्मये रूढो वा, शास्त्रे रूढो वा, काव्ये रूढो वा? अयं साहित्यशब्दः वेदकालादेव समागतो वा, आहोस्वित् मध्ये काले एव आगतो वा? अस्य समानार्थकः शब्दः तत्र वेदे अस्ति वा इत्यादिरूपेण विविधविचाराः प्रावर्तन्त। तत्र विशेषरूपेण आदौ
साहित्यशब्दः पूर्वं प्रवृत्तो वा न वा इति यदि विचारयामः तर्हि वेदेषु अयं शब्दः न श्रूयते इति एतावत् दार्शनिकाः विद्यन्ते, विमर्शकाः विद्यन्ते, तेषां मतमस्ति। ते किं वदन्ति इति चेत् वेदस्य नाम यत् चतुष्टयमस्ति, नाम संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषत् इति ये च चत्वारः भागाः विद्यन्ते, तत्र संहिताशब्दः श्रुतः। संहिता इति शब्दस्य कोऽर्थः इति चेत् उच्यते हि गतौ इति धातुपाठः। हि गतौ इति धातुपाठात् तत्र तप्रत्ययोगात् स्त्रियां सुश्लिष्टता इत्यर्थवाचकः संहिता इति शब्दः व्युत्पन्नः प्रतीयते इति वदन्ति। नाम सुश्लिष्टार्थे संहिताशब्दः तत्र प्रयुक्तो विद्यते इति विमर्शकानाम् अभिप्रायः। श्लिष्टता नाम उभयोः पदार्थयोः मेलनम्। एवञ्च परस्सन्निकर्षः संहिता इत्येवं रूपेणापि व्याकरणे तत्र सूत्रमपि अस्माभिः द्रष्टुं शक्यते। एवञ्च संहिताशब्दात् भिन्नः साहित्यशब्दप्रयोगः वेदादिग्रन्थेषु तत्र न दृष्टः, तद्भिन्नग्रन्थेषु दृश्यते। विशिष्य शास्त्रग्रन्थेषु तत्र साहित्यशब्दः श्रुतो विद्यते। संहिता इति भवतु नाम कुत्र श्रूयते इति चेत् साहित्यमात्रं पूर्वोक्तं हेतुस्तत्रोपयुज्यते, साहित्यमात्रं तत्रोक्तमिति पदम्। एवम् इह साहित्यमेव इदम् एकस्य सहभाविना इति इत्यादिरूपेण साहित्यशब्दः तत्र श्रुतः विद्यते। तत्र अनन्तरं किमस्ति, पदवाक्यप्रमाणेषु तदेतत् प्रतिबिम्बितं यो योजयति साहित्ये तस्य वाणी प्रसीदति इत्येवं रूपेण तत्रापि साहित्यशब्दः श्रुतः। एवं नमोस्तु साहित्यरसाय तस्मै इत्यादिरूपेण तत्र विभिन्नार्थकः साहित्यशब्दः तत्र अस्माभिः विशेषरूपेण द्रष्टुं पार्यते। किन्तु पश्यन्तु, साहित्यं नाम किम्? सहितयोर्भावः साहित्यमित्यादिरूपेण वयं व्युत्पत्तिं शृणुमः। किन्तु भर्तृहरिणा यः श्लोकः प्रोक्तः तत्र साहित्यशब्दप्रयोगः तेन कृतः। तर्हि साहित्यशब्दः काव्यमात्रपरो वा आहोस्वित् विद्यायामपि सह रूढो वा इति चिन्त्यमाने साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणन्न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम्। अत्र साहित्यसङ्गीतकलाविहीनः इति एकं वाक्यमस्ति। नाम साहित्ये एवं संगीतकलायां च यः तावत् हीनः भवति, नाम निपुणः न भवति, अथवा सः तादृशं शास्त्रं नाधीतवान्, सः कीदृशः भवति चेत् साक्षात् पशुः पुच्छेन विषाणेन च हीनः इति। सः तृणं न खादति, किन्तु तृणं न खादन्नपि जीवमानः यत्तद्भागधेयं परमं पशूनाम् इत्यादिरूपेण वदति। अत्र साहित्यशब्दस्य अर्थः कः भवेत्? साहित्यशब्दः तत्र काव्यं, साहित्यशब्देन काव्यं स्वीक्रियते वा इति चेत् स्वप्नेपि अस्माभिः स्वीकर्तुं न शक्यते। यतोहि साहित्यशब्दस्य काव्य
काव्यार्थरूपः अर्थः यदि स्वीक्रियेत तर्हि अन्ये ये शास्त्रकाराः भवन्ति काव्यसम्प्रदायभिन्नाः ये काव्यसम्प्रदायभिन्नाः भवन्ति तेषां तत्र आकुलीभूतत्वम् अर्थात् काव्यभिन्नेषु दर्शनादिशास्त्रेषु कृतभूरिपरिश्रमाः ये विद्वांसः चकासति ते पुच्छविषाणहीनपशवः इति अर्थः आगच्छति। अतः अत्र साहित्यशब्दः न काव्यपरः अपि तु ज्ञानार्थवाची न तु काव्यार्थवाची इति स्वीकरणीयम्। यतोहि साहित्यमिति चेत् वस्तुतः विपुलं भवति। समुद्रस्य यथा अगाधः अस्माभिः तत्र वक्तुमेव न शक्यते तद्वत् साहित्यं नाम तत्र वाङ्मयं वा किम् इति विषये अस्माकं महती विचिकित्सा भवति। एवञ्च अत्र साहित्यशब्दः ज्ञानार्थवाची न तु काव्यार्थवाची। एवं व्युत्पत्तिः तत्र स्वीकर्तुं शक्यते। हि गतौ वृद्धौ इति धातुपाठफलात् सम्यक् हिनोति जानाति इत्यर्थमनुसन्धाय तप्रत्ययो योगात् ज्ञानवान् इत्यर्थकः सहितशब्दः सिद्धो भवेत्। एवञ्च भावार्थकष्यन् प्रत्यययोगाच्च साहित्यमिति जातं तस्य अर्थः ज्ञानम्। एवञ्च विद्याविहीनः पशुः इति एकं वाक्यम् अस्माभिः श्रूयते। एवञ्च विद्याशब्दः तत्र प्रयुक्तः अस्ति। नाम सर्वाः विद्याः भवन्ति, केवलं साहित्यविद्या नास्ति, अन्याः अपि विद्याः तत्र विद्योतन्ते। अतः विद्याविहीनः पशुः इति वाक्यं यद्भवति एतद्वाक्यं पूर्वोक्तवाक्यस्य तावत् सहमतिं ददाति एवं दृढयति च। एतादृशः साहित्यशब्दः तत्र ज्ञानार्थे एव यदि स्वीक्रियते तर्हि समीचीनं भवति। आदौ साहित्यशब्दस्य ज्ञानम् इति अर्थं मनसि विधायैव अस्माकं पूर्वजाः ये भवन्ति ते संस्कृतवाङ्मयम् अथवा साहित्यम् इति स्वीकृत्य वैदिकसाहित्यं लौकिकसाहित्यम् इदं साहित्यम् इत्यादिरूपेण तत्र व्यवहारम् अकुर्वन्। एवञ्च एतादृशरूपेण वैदिकसाहित्यं लौकिकसाहित्यमित्यर्थेन साहित्यम् इति शब्दः ज्ञानार्थे तत्र प्रयुक्तः अस्ति। एतावता हितेन सह यद्वर्तते तत्सहितं तस्य भावः साहित्यम् इति लोकहितकामनया निर्मितं यद्वाङ्मयं भवति तदेव साहित्यपदवाच्यं भवति इति वयम् तत्र अनुभवामः। अर्थात् लोकस्य आनुगुण्यकारकं पुष्टिकारकं वाङ्मयं साहित्यम् इति उच्यते। अस्तु, इदानीं साहित्यशास्त्रमित्युक्तं शास्त्रं नाम किं? वयं जानीमः शास्ति अनेन इति शास्त्रं, शासनात् शास्त्रमिति, शासनकरणं शास्त्रमिति। वस्तुतः शास्त्रं नाम वेदः भवति। आदौ शास्त्रस्य व्युत्पत्तिरूपः एकः श्लोकः तत्र विद्यते। प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा पुंसां येनोपदिश्येत तच्छास्त्रमभिधीयते इति। वयं जानीमः वेदः एव शास्त्रशब्दवाच्यः भवति। अत एव उच्यते वेदशास्त्रात् परं नास्ति अथवा वेदात् शास्त्रं परं नास्ति न दैवं केशवात् परमिति। एवञ्च तत्र एतादृशरूपेण वेद अविरुद्धानि यानि भवन्ति तानि अपि शास्त्रशब्दवाच्यानि भवन्ति।
अस्माकं तत्र वाङ्मये विशेषरूपेण श्रुतिः, स्मृतिः, इतिहास, पुराण, काव्य, नाटक, शास्त्रादिकं सर्वं तत्र अन्तर्भवति। श्रुत्यविरुद्धं यत् प्रतिपादयति तदेव आस्तिकमतं भवति। एवञ्च शास्त्राणि तत्र आगतानि, एवं वेदाङ्गादिकं सर्वमपि तत्र आगच्छति। स्मृतयः, पुराणानि, इतिहासः, काव्यानि, नाटकानि इत्यादीनि तत्र अन्तर्भवन्ति। एतेषु साहित्यशास्त्रम् अन्यतमं भवति। न्यायशास्त्रमस्ति, सर्वस्यापि शास्त्रस्य प्रामाणिकत्वम्, उपादेयत्वं च बहुभिः उच्यते। इदं शास्त्रम् अस्य विशेषस्य कृते प्रमाणितं भवति इत्येवं रूपेण तत्र उच्यते। शास्त्रस्यास्य प्रामाणिकत्वम्, उपादेयत्वं नाम साहित्यशास्त्रस्य प्रामाणिकत्वम्, उपादेयत्वं च स्वीकरणीयमस्ति। शास्त्रस्य शास्त्रत्वसम्पादनं करणीयम्। अन्यथा प्रयोजनमनुद्दिश्य न मन्दोपि प्रवर्तते। अत्र प्रामाणिकता नास्ति चेत्, उपादेयता नास्ति चेत् को वा जनः तत्र प्रवृत्तिं प्राप्नोति। एवञ्च वस्तुतः साहित्यशास्त्रम् इति यदा अन्ये शृण्वन्ति, ये तावत् वेदाङ्गशास्त्रादिषु कृतभूरिपरिश्रमाः भवन्ति, ते कदाचित् अस्मिन् विषये तत्र औदासीन्यं प्रकटयन्ति इति कश्चन लोकापवादः विद्यते। किन्तु यः शास्त्रं पठति सः तावत् पूर्वं काव्यानि एवं व्याकरणम् एतादृशरूपेण पठित्वैव सः शास्त्रपठने नियुक्तो भवति। अतः अधीत तत्र अमर एतद् भवति, एवं काव्य, नाटक, अनधीतशास्त्रः इत्यादिरूपेण अस्माकं तत्र लक्षणं भवति। बालो नाम कः इत्यादिषु। एवञ्च साहित्यशास्त्रश्रवणेन बहूनां तावत् किमस्य शास्त्रत्वम् अङ्गीकरणीयं वा, किमस्ति अस्मिन् शास्त्रे, अस्माकं शास्त्रे यत् पाण्डित्यम् अस्ति, किं तत् पाण्डित्यं साहित्यशास्त्रे अस्ति वा इति बहूनां तावत् विप्रतिपत्तयः तत्र भ्राजन्ते। इदं शास्त्रम् अत्यन्तं सुलभमस्ति, तेन बुद्धिविकासः न भवति। यथा न्यायशास्त्रादिकं विद्यते, तैः शास्त्रैः जायमानः यः बुद्धिविकासः, तादृशबुद्धिविकासः साहित्यशास्त्रेण तत्र भवति वा इति बहूनां तत्र अस्ति संशयः। अयि भोः महान्तः, इदं हि शास्त्रं वस्तुतः वेदाविरुद्धं तत्त्वं प्रतिपादयति अनायासरूपेण। सर्वमपि वाङ्मयम् अत्र तावत् निबिडमस्ति। अतः अत्र राजशेखरः इति यः काव्यमीमांसाकर्ता भवति, सः एवं रूपेण अस्य शास्त्रस्य प्रामाणिकताम् एवं उपादेयतां च तत्र दृढयति स्वकीये काव्ये। यथा उच्यते काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् इति। तत्र पश्यन्तु, समष्टिः सर्वशास्त्राणां साहित्यमभिधीयते। एतदेकमेव वाक्यमलं। काणादं पाणिनीयं च सर्वशास्त्रोपकारकमिति वयम् अङ्गीकुर्मः, किन्तु सर्वशास्त्राणां समिष्टिरेव साहित्यम् इति वयं ब्रूमः। तदपि न, यथा वेदाङ्गानि विद्योतन्ते, नाम वेदार्थ अवगमनाय वेदाङ्गानि प्रावर्तन्त, तथा साहित्यशास्त्रमपि
उपकारकत्वात् अलङ्कारः सप्तमम् अङ्गम् इत्यपि अस्ति। उपकारकत्वात् अलङ्कारः सप्तमम् अङ्गम् इति। ऋते च तत्स्वरूपपरिज्ञानादेव अर्थ अनवगतिः। भोः, यः तावत् साहित्यशास्त्रे परिश्रमं नाकरोत् सः वेदार्थ अवगमने तावत् सः अशक्तो भवति। अतः अवश्यं साहित्यशास्त्रं तावत् अध्येतव्यमेव। एवञ्च साहित्यशास्त्रस्य एतादृशरूपेण अयं राजशेखरः माहात्म्यं तावत् प्रत्यपादयत्। भोः, विद्यन्ते बह्व्यः विद्याः, तासु विद्यासु साहित्यशास्त्रस्यापि अस्ति वा स्थानम् इति चेत् वदति, साहित्यविद्या न स्वतन्त्रविद्या अपितु तर्कत्रयी वार्ता दण्डनीतिनामधेयानां चतसृणामपि विद्यानां निष्यन्दमधिगच्छति। अतः पंचमी साहित्यविद्येति यायावरीयः सा हि चतसृणामपि विद्यानां निष्यन्दः इति स्पष्टं प्रतिपादयति। शास्त्रमिदं वेदानां लौकिककाव्यग्रन्थानां च ज्ञानाय नितान्तम् अपेक्षितमस्ति। किमर्थं नाम संस्कृतस्य सर्वेषु शास्त्रेषु, इदानीं साहित्यमित्युच्यते, समष्टिः सर्वशास्त्राणां साहित्यम् अविधीयते इत्युक्तम्। अस्य वाक्यस्य कः सारः इति चेत्, सर्वेषु शास्त्रेषु ये ये सारभूताः विषयाः सन्ति तेषां सर्वेषां सारभूतानां विषयाणां संग्रहरूपमेव साहित्यं भवति इति स्पष्टं ब्रवीति। अतः साहित्यशास्त्रस्य एतादृशः महिमा तत्र चकास्ति। एवं शास्त्रस्यास्य नामान्तराणि बहूनि विद्यन्ते। किमर्थं नाम लोके तावत् केचन अलङ्कारशास्त्रम् इति वदन्ति, केचन साहित्यशास्त्रमिति, केचन सौन्दर्यशास्त्रमिति, केचन काव्यशास्त्रमिति, अपरे क्रियाकल्पम् इति, एवम् अन्ये च तत्र सहृदयशास्त्रमित्येवं रूपेण निगदन्ति। तत्र सर्वस्य नाम्नः किं वा औचित्यमस्ति, का वा व्युत्पत्तिः तत्र अस्माभिः वक्तुं शक्यते इति एकवारं परिशीलनीयम्। यतोहि साहित्यशास्त्रस्य महिमा तावत् वस्तुतः अनिर्वचनीयः भवति। साहित्यशास्त्रम् इत्यस्ति। अस्माभिः पूर्वमुक्तम्, एवं कवयः अपि एवं वदन्ति, शब्दार्थौ सहितौ काव्यमिति प्रसिद्धिरस्ति। अतः नाम तयोः शब्दार्थयोः सहभावः एव साहित्यम् इति कृत्वा अस्य साहित्यशास्त्रम् इति नाम। एवं काव्यशास्त्रं कवेः कर्म काव्यं भवति। कविः कीदृशः भवति? स तु सूक्ष्मदर्शी भवति। कविः क्रान्तदर्शी कविः इत्युच्यते। अतः तादृशस्य कवेः या रचना भवति सैव काव्यशब्देन तत्र उच्यते। एवञ्च तत्स्वरूपं काव्यस्वरूपं ज्ञापयितुं प्रवृत्तम् उद्दिष्टं वा यत् शास्त्रं भवति तदेव काव्यशास्त्रम् इत्युच्यते। एवं सौन्दर्यशास्त्रमित्यपि अस्य नामान्तरमस्ति। तत्र उच्यते सौन्दर्यं नाम काव्यं तावत् परमरमणीयं भवति। तत्र कविः सुन्दरतया वर्णनं करोति। वयं जानीमः, अमुं श्लोकं सर्वदापि वयं स्मरामः, यानेव शब्दान् वयम् आलपामः, यानेव चार्थान् वयम् उल्लिखामः, तैरेव विन्यासविशेषभव्यैः सम्मोहयन्ते कवयो जगन्ति।
लोके तावत् यानि पदानि सर्वैः उच्यन्ते तान्येव पदानि कवयः स्वीकृत्य समीचीनतया तत्र संस्थाप्य एवं रूपेण काव्यानि रचयन्ति। एवम् उदाहरणमपि अस्ति। तत्र शुष्को वृक्षः तिष्ठत्यग्रे इति कश्चन शास्त्रज्ञः वदति। स्वस्य पुरतः विद्यमानं शुष्कं वृक्षं दृष्ट्वा एवं रूपेण वर्णयति। किन्तु यः साहित्यशास्त्रं पठितवान् स तावत् नीरसतरुरिह विलसति पुरतः इत्येवं रूपेण सः वदति। एवञ्च सौन्दर्यशास्त्रम् इति चेत् उच्यते कविः तथा सुन्दरतया वर्णनं करोति। एवं सुन्दराणि मनोहराणि रमणीयानि वर्णनानि भवन्ति। तादृशसुन्दराणाम् एवं रमणीयानां मनोहराणां हृदयङ्गमानां तत्र परिशीलनपरकं शास्त्रमेव सौन्दर्यशास्त्रम् इत्युच्यते। ततश्च अलङ्कारशास्त्रं। पूर्वं तावत् अलङ्कारशब्देनैव अस्य शास्त्रस्य व्यवहारः आसीत्। प्राचीनकाले वेदः काव्यमेव भवति, अत एव तस्य च स्रष्टा भवति कविः। कविर्मनीषी परिभूः स्वयंभूः इति। तत्र बहवः अलङ्काराः विद्योतन्ते। उदाहरणरूपेण द्वा सुपर्णा सयुजा सखाय समानं वृक्षं परिषस्वजाते तयोरन्यः पिप्पलं स्वाद्वत्यनश्नन्यो अभिचाकशक्ति। अतिशयोक्तिरूपः अलङ्कारः अत्र प्रकाशते। एवञ्च अत्र ऋग्वेदमन्त्रः अस्ति। एवं सौन्दर्यम् अलङ्कारः इति वामनमतमस्ति। सौन्दर्यजनकाः अलङ्काराः एव अत्र कारणात् तादृशानां सौन्दर्यप्रतिपादकानाम् अलङ्काराणां निरूपणपरकं यत् शास्त्रं भवति तदेव अलङ्कारशास्त्रमित्युच्यते। वस्तुतः वयं यदि वेदं परिशीलयामः, वेदे विद्यमानानि वाक्यानि परिशीलयामः, तत्र सर्वत्रापि अलङ्काराः विद्योतन्ते। मन्त्रेषु अलङ्कारः। अतः अस्य शास्त्रस्य तावत् उद्भवविकासविषये किं वा वक्तव्यं। प्राचीनमेतत् शास्त्रम्। एतादृशरूपेण तत्र अलङ्कारशास्त्रमिति व्यवहारः। अनन्तरं भवति क्रियाकल्पः इति। क्रियाविधिः वा क्रियाकल्पो वा। क्रियाकल्पनाम्ना प्राचीनकाले अस्य शास्त्रस्य व्यवहारः तत्र विशेषरूपेण श्रूयते। किन्तु केचन नाङ्गीकुर्वन्ति। अथापि क्रियाकल्प इति शब्दः कथमागतः इति चेत् आदिकाव्ये वाल्मीकीये तत्र श्रीमद् रामायणे एकः श्लोकः विद्यते। कलामात्रविशेषज्ञान् ज्योतिषे च परङ्गतान् क्रियाकल्पविदैश्चैव तथा कार्यविशारदान् इति। अत्र क्रियाकल्पविदः इति प्रयोगं कृतवान् भगवान् वाल्मीकि। क्रियाशब्देन किम् अभिधीयते इति चेत् काव्यग्रन्थाः क्रियाशब्देन अभिधीयन्ते। कल्पेन, कल्पशब्देन विधानं, काव्यग्रन्थविधानम् इति अभिप्रेतमस्ति। एवञ्च क्रियाकल्पपदं तत्र साहित्यशास्त्रपरम् इति सर्वेपि निश्चयम् अकुर्वन्। एवं ललितविस्तरः इति बौद्धग्रन्थेपि क्रियाकल्पशब्देन काव्यकारणविधानं तावत् प्रस्तुतमस्ति। एवञ्च याः 64 कलाः विद्यन्ते तासु क्रियाकल्पः इति एका कला विद्यते इत्यपि एकं मतमपि अस्ति। एवञ्च क्रियाकल्पशास्त्रं क्रियाविधिः इत्यपि अस्य साहित्यशास्त्रस्य नामान्तरं विद्यते। सहृदयशास्त्रम्
कविहृदयेन सह समानहृदयाः ये भवन्ति ते एव सहृदयाः। समानं हृदयम् इत्युच्यते किल, एवञ्च कविहृदयेन सह समानहृदयाः ये भवन्ति ते सहृदयाः इत्युच्यन्ते। तादृशानां सहृदयानाम् अत्यन्तम् आस्वादयोग्यं शास्त्रम् एतत् इति कारणात् अस्य सौन्दर्यशास्त्रमित्यपि व्यवहारः अतीव प्राचुर्येण विद्यते। पश्यन्तु भवन्तः, ये ये तावत् शास्त्राणि अधीतवन्तः, नाम एकैकस्यापि विदुषः एकैकं शास्त्रं भवति चेत् कश्चित् न्यायशास्त्रम् अधीतवान्, सम्यक् अधीतवान्, तं वयं कथम् आह्वयामः इति चेत् अयं नैयायिकः इति। यः मीमांसाशास्त्राध्ययनमकरोत् तं तावत् मीमांसकः, यः तावत् वेदान्तशास्त्रमधीतवान् तं वेदान्ती इति वदामः। व्याकरणशास्त्र अध्ययनतत्परं तावत् वैयाकरणः इति। किन्तु यः अलङ्कारशास्त्रवेत्ता, यस्तावत् साहित्यशास्त्रमर्मज्ञः, यस्तावत् सौन्दर्यशास्त्र अभिज्ञः, तं कथमाह्वयामः इति चेत् यद्यपि अयम् आलङ्कारिकः साहित्यिकः इत्यादि सामान्यरूपेण व्यवहारः अस्ति, किन्तु विशेषरूपेण व्यवहारः कः इति चेत् सहृदयाः इति। एतदेव गर्वकारणं भवति अस्माकं साहित्यशास्त्र अध्येतॄणां समेषां। बहुभिः तत्र बहुधा अस्य शास्त्रस्य तावत् वैभवं कथितं। विशेषरूपेण केचन वदन्ति, भोः वेदशास्त्रादिकं विद्यते किल, वेदेभ्यः एव अस्माभिः सर्वं प्राप्तुं शक्नुमः किल, शास्त्रेभ्यः वयं सर्वं ज्ञातुं शक्नुमः किल, तर्हि काव्यशास्त्रस्य का अपेक्षा, साहित्यशास्त्रस्य अपेक्षा का इति विचिकित्सा विद्यते। तदर्थं बहुत्र बहवः आलङ्कारिकाः एवं रूपेण स्वकीयं तत्र मतं प्रत्यपादयन् धर्मार्थकाममोक्षेषु वैचक्षण्यं कलासु च करोति कीर्तिं प्रीतिं च साधुकाव्यनिषेवणम् इति। एवं चतुर्वर्गफलप्राप्तिः सुखादल्पधियामपि काव्यादेव यतस्तेन तत्स्वरूपं निरूप्यते। वस्तुतः तत्र काव्यं विना, अस्माभिः पूर्वमुक्तं वेदः अपि एकं काव्यं, तत्र काव्ये एव सर्वमस्ति। अतः साहित्यशास्त्रं नाम विशेषरूपेण काव्यान्येव तत्र वदन्ति। अतः चतुर्वर्गफलप्राप्तिः नाम धर्मः, अर्थः, कामः, मोक्षः इत्यादयः ये पुरुषार्थाः विद्यन्ते, एतेषां पुरुषार्थानां प्रयोजनं स्वरूपं लक्षणं च वयं वेदादेव ज्ञातुं शक्नुमः। नान्यस्मात् इति या भावना आसीत्, तस्याः भावनायाः निराकरणं कुर्वन्तः कवयः स्वकीये सर्वस्मिन्नपि ग्रन्थे एतदेव उक्तवन्तः। चतुर्वर्गफलप्राप्तिः सुखात् अल्पधियामपि काव्यादेव तस्तेन तत्स्वरूपं निरूप्य, अत एव वयं काव्यानि रचयामः इति। विश्वनाथकविराजः साहित्यदर्पणाख्ये ग्रन्थे अत्यन्तं समीचीनतया सोदाहरणं गद्यरूपेण उक्तवान्। न हि कटुक औषध उपशमनीयस्य रोगस्य सितशर्करोपशमनीयत्वे कस्य वा रोगिणः सितशर्कराप्रवृत्तिः साधीयसे न स्यात्। एकस्य एकः रोगः आगतः, तस्य रोगस्य उपशमनार्थम् औषधसेवनं करणीयं। कदाचित् औषधविशेषस्तावत् कटुरूपेण अस्ति, एवं मधुररूपेणापि अस्ति। सः रोगी कीदृशम् औषधं स्वीकर्तुं प्रयत्नं करोति, कस्मिन् औषधविशेषे तस्य प्रवृत्तिर्भवति इति चेत्, नाम
मधुर औषधेनापि रोगोपशान्तिर्भवति, कटुक औषधेनापि रोगोपशान्तिर्भवति। तर्हि सः रोगग्रस्तः यः भवति कीदृशम् औषधं स्वीकरोति चेत् मधुरमौषधमेव स्वीकरोति। तद्वदिदं साहित्यशास्त्रं मधुर औषधसदृशं। सितशर्कर उपशमनीयत्वे कस्य वा रोगिणः सितशर्कराप्रवृत्तिः साधीयसी न स्यादिति वदति। एवञ्च इदं च काव्यं तादृशम् आनन्ददायकं भवति। अत एव बहवः अस्मिन् शास्त्रे तावत् बद्धादराः सञ्जाताः। मठाचार्यः ब्रह्मसृष्टेः तत्र एवं कविसृष्टेश्च तादृशरूपेण माहात्म्यं प्रतिपादयति। नियतिकृतनियमरहितां ह्लादैकमयीम् अनन्यपरतन्त्रां नवरसरुचिरां निर्मितिम् आददति भारती कवेर्जयति। इयं तावत् स्वतन्त्रा सृष्टिः भवति। वक्रोक्तिजीवितकारः राजानककुन्तकः कथं वदति नाम पश्यन्तु। बहु सम्यक् शास्त्रमहिमानं सः ब्रवीति। लोके तावत् ब्रह्मसृष्टपदार्थाः विद्यन्ते। तेषु पदार्थेषु कोऽपि चमत्कारः नास्ति। तर्हि वदति यथा तत्त्वं विवेच्यन्ते भावास्त्रैलोक्यवर्तिनः यदि तन्नाद्भुतं नाम दैवरक्ता हि किं शुकाः इति। नाम यथा तत्त्वं विवेच्यन्ते त्रैलोक्यवर्तिनः ये पदार्थाः ब्रह्मसृष्टाः भवन्ति ते यथा ततं तत्र उच्यन्ते। किमस्ति तत्र अद्भुतं? किमपि नास्ति किल। दैवरक्ता हि किं शुकाः, पलाशपुष्पकं पुष्पमस्ति किल। एतत् पलाशपुष्पं तावत् प्रकृत्या तावत् रक्तवर्णयुतमेव भवति। अतः किमपि नास्ति इति कृत्वा सः वदति साहित्यार्थसुधासिन्धोः सारम् उन्मीलयाम्यहं। साहित्यार्थसुधासिन्धुः तस्मादहं सारम् उन्मीलयामि इति प्रतिज्ञां करोति। एवमेव धर्मादिसाधनोपायः सुकुमारक्रमोदितः काव्यबन्धः अभिजातानां हृदय आह्लादकारकः इत्यपि वदति अयं कुन्तकः। नाम शास्त्राणि विद्यन्ते, धर्मादिसाधनोपायः शास्त्रेभ्यः अपि प्राप्तुं शक्यते, किन्तु काव्येभ्यः यः उपायः धर्मादिसाधनोपायः प्राप्यते सः कीदृशः इति चेत् सुकुमारक्रमेण उदितः इति वदति। तत्र तावत् कठोरक्रमेण अभिहितः इति कृत्वा एतादृशरूपेण धर्मादिसाधनोपायः सुकुमारक्रमोदितः इति काव्यबन्धं वदति। एवमेव चतुर्वर्गफलास्वादम् अपि अतिक्रम्य तद्विदा काव्यामृतरसेनान्तश्चमत्कारो वितन्यते। पश्यन्तु भवन्तः, चतुर्वर्गफलप्राप्तिः भवति, सुखेन भवति, अल्पधियामपि भवति, अनायासेन भवति इत्येतत् सर्वं आस्तां न। किन्तु तदपेक्षया चतुर्वर्गफल आस्वादमपि अतिक्रम्य उल्लङ्घ्य तद्विदां ये तावत् काव्यविदः भवन्ति तेषां काव्यामृतरसेन अन्तः चमत्कारः विधन्यते। काव्यामृतरसः भवति किल, तेन तावत् अन्तः कश्चन चमत्कारः आगच्छति। एतदेव मुख्यं भवति। एवञ्च तद्वत् अयं वदति वस्तुतः न हि निन्दान्यायः। साहित्यशास्त्रस्य महिमानं वर्णयितुं प्रवृत्तः अयं कविः तस्य शास्त्रस्य महिमानं तादृशरूपेण वदति न हि निन्दान्यायः। कटुक औषधवच्छास्त्रम् अविद्याव्याधिनाशनम् आह्लाद्यमृतवत्काव्यम् अविवेकगदापहम् इत्यपि वदति। पूर्वे उक्तं तत्र विश्वनाथेन कटुक औषधवच्छास्त्रम् कटुक औषधवत् शास्त्रं भवति अविद्याव्याधिनाशनं नाम अज्ञानरोगविनाशकरं भवति। किन्तु एतत् आह्लाद्यमृतवत् काव्यम्
आह्लादि अमृतवत्तपि एतत् मनोरञ्जकत्वरूपं यदमृतं तद्वत् अज्ञानरूप रोग अपहरणं करोति इति महिमानं वर्णयति। एवं रूपेण काव्यस्य वा साहित्यशास्त्रस्य वा उपादेयता तत्र उक्ता। मम्मटाचार्यः तस्य यत् काव्यप्रयोजनमस्ति तत् सर्वदापि सर्वैः अपि आदरणीयम् अस्ति। काव्यं यशसे अर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यपरनिर्वृतये कान्तासंविततयोपदेशयुजे इत्येवं रूपेण काव्यस्य प्रयोजनं वदति। अयि भोः, भवन्तः एवं वदन्ति काव्यालापांश्च वर्जये इति एकं वाक्यमस्ति किल? तर्हि तस्य किं वा? का युक्तिः? किमर्थं तथा उक्तम् इति चेत् वदन्ति वस्तुतः परिवर्धते विज्ञानं, संभाव्यते यशः, अर्जन्ते गुणाः, श्रूयते सुपुरुषचरितं, किं तद्येन न हरन्ति काव्यालापाः। काव्यालापांश्च वर्जयेत् इति भवान् वदति चेत् तर्हि अन्येषां वाल्मीकि व्यासकृत ग्रन्थानां तत्र निरर्थकता भवति। तथा न वक्तव्यं। परिवर्धते विज्ञानं, विज्ञानं तावत् परिवर्धते। संभाव्यते यशः, यशः अपि संभाव्यते, गुणाः अपि अर्ज्यन्ते, श्रूयते सुपुरुषचरितं, नाम एतावत् शोभनाः, एतावत् उन्नताः पुरुषाः भवन्ति, तेषां चरितं वर्ण्यते चेत् काव्यालापाः अत्यन्तं समीचीनाः भवन्ति। एवञ्च उत्तमपुरुषचरितवर्णनेनैव काव्यस्यापि महत्त्वं भवति। वेदः अस्ति, वेदः किं करोति? भगवन्माहात्म्यं वर्णयति। अन्येषां वस्तूनाम्, अन्येषां पदार्थानाम्, अन्येषां देवानां महिमानं वर्णयति। अतः वेदः अत्यन्तम् उत्तमः ग्रन्थः इत्युच्यते। एवञ्च भामहेनापि उक्तम्, उपश्लोक्यस्य माहात्म्यात् उज्ज्वलाः काव्यसम्पदः। उपश्लोक्यस्य माहात्म्यात् यः तावत् समीचीनः राजा भवति अथवा देवः भवति, तस्य वर्णनेन काव्यसम्पदः तावत् उज्ज्वलाः भवन्ति। रुद्रभट्टेनापि उक्तमस्ति, उदारचरितनिबन्धना प्रबन्धप्रतिष्ठा। उदारचरितानां तत्र वर्णनं यत्र क्रियते तदानीं प्रबन्धस्य प्रतिष्ठापि भवति। एवञ्च कवेरल्पापि वाग्वृत्तिः, विद्वत्कर्णावतंसति, नायको यदि वर्ण्येत लोकोत्तरगुणोत्तरः इत्यादि रूपेणापि तत्र उच्यते। एवञ्च एतादृशरूपेण काव्यस्य वैभवम् एतादृशमस्ति। अयि भोः, अन्यदेकम् आभाणकमपि वयं सर्वदापि शृणुमः। काव्यशास्त्रविनोदेन कालो गच्छति धीमतां, व्यसनेन च मूर्खाणां, विद्यया कलहेन च इति। नाम इयं सूक्तिः अस्ति, इदं च सुभाषितमपि अस्ति। काव्यशास्त्रविनोदेन कालो गच्छति धीमतां, धीमतां कालः, बुद्धिमतां प्रज्ञावतां कालः कथं गच्छति इति चेत् एवमेव काव्यशास्त्रविनोद, सर्वदा काव्यपठनं, शास्त्रपठनम् एतेनैव एतेषां कालः गच्छति। व्यसनेन च मूर्खाणां, विद्यया कलहेन च। मूर्खाणां तावत् तत्र एवं रूपेण भवति, निद्रया क्षन्तव्यः, व्यसनेन च मूर्खाणां, निद्रया कलहेन च इति वाक्यं, न तु विद्ये। एवञ्च निद्रया कलहेन च तेषां कालः गच्छति। धीमतां, बुद्धिमतां, प्रज्ञावतां कालस्तावत् एवं गच्छति काव्यपठनेन, शास्त्रपठनेन, तदेव तेषां मुख्यं भवति इत्येवं रूपेण। एवञ्च काव्यशास्त्रप्राधान्यं तावत् दत्तमस्ति। अत एव उच्यते अपारे काव्यसंसारे कविरेव प्रजापतिः अथवा कविरेकः प्रजापतिः। यथास्मै रोचते विश्वं तथेदं परिवर्तते इत्येवं रूपेण अस्ति। एवञ्च अथर्ववेदानुसारम् अस्माभिः पूर्वमुक्तं
वेदः परमात्मनः अमरकाव्यमस्ति इति। अतः पश्य देवस्य काव्यं न ममार न जीर्यते इति अथर्ववेदे उक्तमस्ति। वेदोपि तत्र अमरकाव्यमस्ति इति कृत्वा सर्वकाव्य अधिगमेनैव वयं ज्ञातुं प्रभवामः। ततश्च अधुना साहित्यशास्त्रप्रमेयाः साहित्यशास्त्रं किमर्थमस्माभिः अध्येतव्यमस्ति, का वा सम्पत् तत्र चकास्ति, तत् सर्वमस्माभिः ज्ञातव्यं। का वा पद्धतिरस्ति, का वा रीतिरस्ति, का वा शैलिरस्ति इत्यादि। तादृशकाव्यस्य महिमा कः इत्यपि अस्माभिः ज्ञातव्यमस्ति। वेद स्मृति इतिहास पुराणानाम् अपेक्षया काव्यं कथं सर्वेषाम् उपकारकं श्रेयोदायकं च भवति इत्येतस्मिन् विषये तत्र भवान् विद्यानाथः प्रतापरुद्रीये स्वकीये अलङ्कारग्रन्थे एवं ब्रवीति। यतोहि वेदः विद्यते, पुराणानि विद्यन्ते, तदनन्तरं काव्यानि। वयं शृणुमः प्रभुसंहित, सुहृत्संहित, कान्तासंहितं कथं मोहयत इति चेत् अद्भुतरूपेण एकेन श्लोकेन वदति, यद्वेदात् प्रभुसंहितादधिगतं शब्दप्रधानाच्चिरं यच्चार्थप्रवणात् पुराणवचनात् इष्टं सुहृत्संहितात् कान्तासंहितया यया सरसतामापाद्य काव्यश्रिया कर्तव्ये कुतुकी बुधो विरचितः तस्यै स्पृहां कुर्महे। पश्यन्तु भो, कथं श्रवणपेयः अयं श्लोकः। कवयः कथं लिखन्ति, तेषां वर्णनाशैली कथमस्ति। किमर्थं काव्यं पठनीयमिति चेत् एतदर्थमेव। वस्तुतः प्रयोजनविषये उक्तं, सद्यः परनिर्वृतिः तदेव मुख्यम्। एवञ्च आह्लाद्यमृतवत् काव्यमित्यादिकम् उक्तम्। अत्र पश्यन्तु, यद्वेदात्, वेदात् वेदः कीदृशः, प्रभुसंहितात् अधिगतं शब्दप्रधानाच्चिरं, प्रभुसंहितात् वेदात्, एवं अर्थप्रसुहृत्संहितात् पुराणवचनात्। नाम वेदे पुराणे तत्र विधिनिषेधादिकं वेदः किं करोति, विधत्ते भवान् इदं कुरु, इदं मा कुरु इत्येवं रूपेण विधि निषेधादिकं वेदः करोति। एवं सुहृत् न पुराणवचनम्, इदं सुहृत्संहितं भवति। वेदस्तावत् प्रभुसंहितरूपेण स्वीक्रियते। किन्तु कान्तासंहितया युक्तं, तत्रापि कान्तासंहितया उपदेशविधे उपदेशवाक्यम् इत्यस्ति किल। विशेषः कः नाम कामिनी काचित्। सा किं करोति, स्वकटाक्षवीक्षणैरेव किमपि न वदति, तूष्णीं तिष्ठति सा। स्वकान्तं कथं नाम अभिलषिते कर्मणि प्रवर्तयति, तत् अनभिलषिते कर्मणि निवर्तयति। कामिनी, तस्याः तादृशं सामर्थ्यमस्ति इति वदति। कटाक्षवीक्षणादि तत्र विलासैरेव कान्तं तावत् कामिनम् आवर्जयन्ति। मम इदम् अभिलषितं कुरु, मम इदम् अनभिलषितं मा कुरु इति अनुक्त्वैव सर्वं सम्पादयति। तद्वत् काव्यश्रीः अपि व्यञ्जनाव्यापारेणैव रामादिवत् वर्तितव्यं न रावणादिवत् इति पुंसः कर्तव्ये प्रवर्तयति निवर्तयति च। अतः तादृशकाव्यश्रियै स्पृहां कुर्महे इति अद्भुतरूपेण विद्यानाथः वदति। एवञ्च काव्यं दृष्ट अदृष्ट फलजनकतया बहूपयुक्तं विद्यते। अतः काव्यशास्त्रम् अथवा काव्यम् अस्माभिः पठनीयं। वस्तुतः अन्येषु शास्त्रेषु अपि शब्दार्थौ स्तः, तदपि साहित्यं भवति किल। किन्तु अत्र शब्दार्थौ कथं भूतौ भवितव्यौ इत्यत्र राजानककुण्टकः स्पष्टयति। तत्र वक्रोक्तिजीविते
समसर्वगुणौ सन्तौ सुहृदाविव संगतौ परस्परस्य शोभायै शब्दार्थौ भवतौ यथा। सुहृत् नाम सुहृदौ सुहृदौविव संगतौ इमौ शब्दार्थौ समसर्वगुणौ सन्तौ सुहृदाविव संगतौ परस्परस्य शोभायै शब्दार्थो भवतो यथा। इदमेव साहित्यशास्त्रस्य तत्र विशेष अयमेव महिमा भवति। कथं नाम उभयोः नाम शब्दार्थयोः परस्परं स्पर्धा अस्ति। नाम शब्दं दृष्ट्वा अर्थः स्पर्धते। अर्थं नाम शब्दसौन्दर्यं दृष्ट्वा अर्थः तावत् तेन शब्देन स्पर्धते। एवं अर्थसौन्दर्यं दृष्ट्वा शब्दः तेन स्पर्धते। उभयोः अपि स्पर्धाधिरोहः इत्युच्यते। समसर्वगुणौ समानौ गुणौ शब्दः अर्थः सन्तौ सुहृदाविव संगतौ परस्परस्य शोभायै शब्दार्थो भवतो यथा इति अस्ति। ततोरुणपरिस्पन्दमन्तीकृतवपुष्यसि दध्रे कामपरीक्षाम कामिनी गण्डपाण्डुता इति उदाहरणश्लोकः अस्ति। वस्तुतः परिचयात्मकः अयं तावत् प्रस्तावः, न तु विशेषरूपेण कथनार्थम्। एतादृशस्य काव्यस्य लक्षणं तावत् काव्यलक्षणमस्ति, काव्यकारणमस्ति, काव्यभेदः अस्ति, काव्यप्रयोजनमस्ति। आलङ्कारिकाणां मध्ये महान् मतभेदः विद्यते। तत्र केचन शब्दकाव्यमिति, अपरे अर्थकाव्यमिति, अन्ये शब्दार्थो काव्यमित्यादिरूपेण वदन्ति। सामान्यरूपेण तत्र मम्मटाचार्यः तददोषो शब्दार्थौ सगुणो अनलङ्कृतीपनक्वापि इति काव्यलक्षणं वदति। विश्वनाथस्तावत् वाक्यं रसात्मकं काव्यमिति वदति। जगन्नाथपण्डितस्तु रमणीयार्थप्रतिपादकशब्दकाव्यमिति वदति। चण्डीदासस्तु आस्वादजीवादपदसन्दर्भः काव्यमित्येव वदति। किन्तु केचन प्राचीनाः बहवः आलङ्कारिकाः भामहादयस्तावत् शब्दार्थो काव्यमिति भामः, शब्दार्थो काव्यमिति दृढाचार्यः, शब्दार्थो निर्दोषौ सगुणौ प्रायः सालङ्कारो काव्यमिति वाग्भटाचार्यः। कुन्तकेन तावत् शब्दार्थौ सहितो वक्रकविव्यापारशालिनी बन्धे व्यवस्थितो काव्यं तद्विदाह्लादकारिणी इति वदति। आनन्दवर्धनाचार्येण ध्वन्यालोके सकृते हृदयाह्लादि शब्दार्थमयत्वमेव काव्यलक्षणमित्येवं वदति। विद्यानाथेन प्रतापरुद्रीये गुणालङ्कारसहितौ शब्दार्थो दोषवर्जितौ गद्यपद्यो भवेन् काव्यं काव्यविदो विदुः इत्येवं रूपेण काव्यलक्षणं तत्र। अत्र अनेन किं ज्ञायते शब्दार्थो काव्यमिति प्राचीनवचनं स्वीकुर्मः। अत एव काव्यसम्पत् का भवति इति चेत् रसप्रधानाः शब्दार्थाः गुणालङ्कारवृत्तयः रीतयश्च यती शास्त्रप्रमेयं काव्यपद्धतिः इति तत्र सुस्पष्टरूपेण वदति अयं विद्यानाथः। नाम पूर्वोक्तलक्षणं प्रतिपादयति। इदानीं काव्यस्वरूपं कथं भवति, काव्यश्रीः कथं भवति इति चेत् इदमस्माभिः ज्ञातव्यं। एकस्मिन्नेव एकस्यां श्लोकपरम्परायां सर्वे विषयाः तत्र आगताः विद्यन्ते। शब्दरसप्रधानाः शब्दार्थाः, गुणः, अलङ्कारः, वृत्तिः, रीतिः एतत् सर्वमपि तत्र भवति। अतः उच्यते शब्दार्थो मूर्तिराख्यातौ नाम शरीरं जीवितं व्यङ्ग्यवैभवं सर्वमपि काव्यं तत्र व्यङ्ग्यप्रधानं भवति चेत् सरसं भवति। तत्र रसः प्रधानः भवति। हारादिवदलङ्काराः तत्र स्युः उपमादयः, श्लेषादयः गुणाः, तत्र शौर्यादिः इव स्थिताः आत्मगुणाः, आत्मोत्कर्षवहास्तत्र स्वभावा इव रीतयः, शोभामाहायिकीं प्राप्ता वृत्तयः कैशिक्यात्, एवं पदानुगुण्यविश्रान्तिः शय्या शय्येव सम्मता, रसास्वादप्रभेदाः स्युः, पाकाः पाका इव स्थिताः इत्येवं रूपेण तत्र उक्तः अस्ति। एवं प्रख्याता लोकवदीयं सामग्री काव्यसम्पदः इति सम्पूर्णस्यापि काव्यसम्पद्विशेषस्य प्रतिपादनं कृतवान् अयं विद्यानाथः स्वकीये प्रतापरुद्रीये अलङ्कारग्रन्थे। एवञ्च रस गुण अलङ्कार रीति वृत्ति शय्या पाकः इत्येतत् सर्वमपि तत्र प्रोक्तमस्ति। वस्तुतः रसप्रधानाः रसास्वादनमेव काव्यस्य तावत् मुख्यं लक्ष्यं भवति। अतः विश्वनाथकविराजः वदति सत्त्वोद्रेकाधखण्डस्वप्रकाशानन्दचिन्मयः वेद्यान्तरस्पर्शशून्यः ब्रह्मानन्दसहोदरः
लोकोत्तर चमत्कार प्राणः कैश्चित् प्रमातृभिः स्वाकारवद् अभिन्नत्वेन अयम् आस्वाद्यते रसः इत्येवं रूपेण रसस्वरूपं वर्णयति। एवञ्च एवं तादृशरसनिष्पत्तिः विभाव अनुभाव विचार इत्यादि रूपेण रसः एव तत्र प्रधानरूपेण तत्र काव्यज्ञा रसमेव प्रधानरूपेण काव्यज्ञाः स्वीकृतवन्तः। एवं जगन्नाथपण्डितः स्वकीये रसगंगाधराख्ये ग्रन्थे रसो नाम कः इति अत्यद्भुतरूपेण वर्णयति। समुचित ललित सन्निवेशचारुणा तत्र काव्येन समर्पितैः सहृदय हृदयं प्रविष्टैः तदीय सहृदयता सहकृतेन भावना विशेष महिम्ना विगलित दुष्यंत रमणीयत्वादिभिरलौकिक विभाव अनुभाव अनुभाव्य विचारैः शब्दव्यपदेश्यैः शकुन्तलादिभिः आलम्बन कारणैः चंद्रिकादिभिरुद्दीपन कारणैः अश्रुपातादिभिः कार्यैः चिंतादिभिः सहकारिभिश्च संभूय प्रादुर्भावितेन अलौकिकेन व्यापारेण तत्काल निवर्तित आनंदांशावतरण ज्ञानेन अतएव प्रमुष्ट परिमित प्रमात्रदिन धर्मेण प्रमात्र स्वप्रकारतया वास्तवेन निजस्वरूपानंदेन सह गोचरीक्रियमाणः अग्निविष्ट वासनारूपः रत्यादिरेव रसः इत्येवं रूपेण सः वदति। एवञ्च विशेषरूपेण अत्र रसः एव प्रधानः भवति इति। तत्र वयं जानीमः कविः नाम कः। वयं कविर्मनीषी परिभू स्वयंभूः इत्यादिरूपेण वयं तत्र उक्तवन्तः। उच्यते तत्र यादवाभ्युदये वेदान्तदेशिकेन सकविः कथ्यते स्रष्टा रमते यत्र भारति रसभावगुणीभूतैः अलङ्कारैः गुणोदयैः। नाम स एव कविः कथ्यते स्रष्टा यत्र भारती रमते। अस्माभिः पूर्वमेव उक्तं रसभावगुणीभूतैः अलङ्कारैः गुणोदयैः इत्येवं रूपेण। एवमेव अन्यस्मिन्नपि काव्ये कस्यचिदेव कदाचित् दयया विषयं सरस्वती विदुषः आनीय झटिति घटयति तमन्यो व्रजते जनो येन वैदग्धी इत्येवं रूपेण। वयं लौकिक साहित्यं यदि पश्यामः यदि काव्यकारणविषये काव्यहेतुविषये च तत्र महान् विषयः विद्यते। काव्यस्य कारणं किं भवति, काव्यस्य हेतुः इति हेतुस्तदुद्भवे इत्यादिरूपेण तत्र जगन्नाथपण्डितेन कविगता केवला प्रतिभा एव कारणमित्यादिरूपेण तादृशरूपेण काव्यकारणविषये काव्यभेदविषये काव्यं तावत् वस्तुतः सामान्यरूपेण द्विविधमस्ति। दृश्यश्रव्यभेदेन काव्यं द्विविधमस्ति। तत्र श्रव्यकाव्यं त्रिविधं भवति, दृश्यकाव्यं दशविधं भवति। एतत् सर्वमपि तत्र उक्त्वा तादृशं श्रव्यकाव्यं वा तादृशं दृश्यकाव्यं वा अस्माभिः पठनीयम्, अस्माभिः आस्वादनीयम्। एतदेव साहित्यशास्त्रस्य अयमेव महिमा इति वर्णयति। वस्तुतः भगवान् वाल्मीकि लौकिकसाहित्यस्य स एव भवति। अतः उच्यते मधुमयभणितीनां मार्गदर्शी महर्षिः इत्यस्ति। नाम करबदरसमानम् इत्यादि प्रेक्ष्य दृष्ट्या प्रतीच्य शुभमतनुतकाव्यं स्वादुरामायणाख्यं मधुमयभणितीनां मार्गदर्शी महर्षिः इत्येवं रूपेण वर्णयति। एवं पूर्वं कविशब्दः लौकिकवाङ्मये तावत् जाते जगति वाल्मीकौ कविरित्यभिधा भवति। कवी इति ततो व्यासे कवयस्त्वयि दण्डिनी इत्येवं रूपेणापि विद्यते। अतः तत्र वेङ्कटाध्वरी महोदयाः विश्वगुणादशचम्पू काव्ये एतान् कवीन् तावत् नमन्ति। प्राचेतसव्यासपराशराद्याः प्राञ्चः कवीन्द्राः जगदञ्चितास्ते गोष्ठी नवीनापि महाकवीनां पूज्या गुणज्ञैः भुवनोपकर्त्री। नवीनापि गोष्ठी महाकवीनां पूज्या भवति इति कृत्वा कवीनां नवीनापि गोष्ठी पूज्या इत्युक्तमस्ति। एवं कति कवयः सन्ति तत्र पश्यन्तु भवन्तः इति चेत् ते एवं वदन्ति मागश्चोरः मयूरः मुररिपुरपरः भारविस्सारविद्यः
अत्र चोरशब्देन बिल्हणः उच्यते। मागश्चोरो मयूरो मुररिपुरपरो भारविस्सारविद्यः श्रीहर्षः कालिदासः कविरतभवभूत्याह्वयो भोजराजः श्रीदण्डी डिण्डिमाख्यः श्रुतिमकुटगुरुर्भल्लटो भट्टबाणः ख्याताश्चान्ये सुबन्ध्वादयैः कृतिविर्विश्वमाह्लादयन्ति। विश्वमाह्लादयन्ति नाम विश्वे विद्यमानाः जगति विद्यमानाः लोके विद्यमानाः ये भवन्ति ते सर्वेपि काव्यं पठित्वा आनन्दम् अनुभवन्ति। एतदेव अयमेव काव्यस्य महिमा भवति नान्या। अतः विश्वे विद्यमानानां सर्वेषाम् आह्लाददायकं भवति एतत् काव्यम्। एतदेव साहित्यशास्त्रं भवति। एतादृशरूपेण साहित्यशास्त्रं सहृदयशास्त्रं भवति। अस्य शास्त्रस्य परिचयः अस्माभिः अद्य प्रदत्तः विद्यते, किन्तु किञ्चिदेव एतत्। तत्र महिमा तु वाचा वक्तुं न शक्यः। यथा उच्यते अनन्वयालङ्कारः, गगनं गगनाकार, सागरः सागरोपमः, रामरावणयोर्युद्धं रामरावणयोरिव, तद्वत् साहित्यशास्त्रस्य महिमा तावत् केनापि कदापि वक्तुं न शक्यते। अतः एतावत् संस्कृतभाषाप्रणयिनः, एतावत् शास्त्रज्ञानजिज्ञासवः ते सर्वेपि साहित्यशास्त्र अध्ययने रताः भूत्वा तत्र कवीनाम् अनुग्रहबलेन काव्यानि पठित्वा भवन्तः सर्वेपि तत्र रसास्वादनं कुर्वन्तु इति सम्प्रार्थ्य एतादृशम् अवसरं प्रदत्तवद्भ्यः संस्कृतभारतीकार्यकर्तृभ्यः भूयो भूयः धन्यवादान् व्याहृत्य विरमामि। स्वस्ति।